नमस्ते प्रिय प्रेक्षकाः. अत्र श्रीमदा मेल्पत्तूर् नारायणभट्टवादेन विरचितात् श्रीमन् नारायणीयात् कपिलावतारमिति चतुर्दशतम दशकात् समुद्धृतः सप्तमः श्लोकः अहमत्र पठामि. स पुनस्त्वदुपासनप्रभावात् दयिता कामकृते कृते विमाने वनिताकुलसङ्कुलो नवात्मा व्यहरेद्देवपथेषु देवहूत्या. अतः श्लोकस्य पदच्छेदः. सः पुनः त्वदुपासनप्रभावात् दयिता कामकृते कृते विमाने वनिताकुलसङ्कुलः नवात्मा व्यहरन् देवपथेषु देवहूत्या. अनन्तरं श्लोकस्य अस्य अन्वयः. सः पुनः त्वदुपासनप्रभावात् दयिता कामकृते कृते विमाने वनिताकुलसङ्कुलः नवात्मा देवपथेषु देवहूत्या व्यहरत्. अन्ते श्लोकस्य सारांशश्च. भवदुपासनप्रभावात् लब्धवरः सः कर्दमः स्वपत्न्याः आग्रहानुसारेण निर्मिते मनोहरीभिः परिचारिकाभिः सङ्कुले दिव्यविमाने देवस्थानेषु सञ्चरन् तया देवहूत्या साकम् अरमत् च. धन्यवादः.